अङ्गं हरे पुलकभूषणमाश्रयन्ति ऋङ्गङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपाप्रणिहितानि गतागतानि मालादिशोर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्देवरोदरसहोदरमिन्दिराय आमीलिताक्ष अधिगम्य मुदा मुकुन्दम् आनन्दगन्धमनिवेशमुनङ्गतन्त्रम् आकेकरस्थितगनीनिकपक्ष्मनेत्रं पुत्रे भवेन्मम भुजङ्गशयङ्गनाय बाह्वन्तरे मधुजितः श्रुतकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमाहतु मे कमलालयाय कालाम्बुदालिललितोरसकैटभारे धाराधरे स्फुरति या दडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः किल्यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनिमन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालय कन्यकाय दद्दाद्दयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्च विहङ्गशिशौ विषण्णे दुष्कर्मधर्मपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाह इष्टाविशिष्टं तयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृशिष्टमं पुष्करविष्टराय गीतेर्वदेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्तविकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शाङ्गल्युधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिर्रचितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी तद्वन्दनानि दुरताहरणोदितानि मामेव मातरमिषं कल्यन्तु मान्ये यत्कटाक्षसम्पासनाविधिसेवकस्य सकलार्थसम्पदा सन्तनोति वचनाङ्गमानस्यस्त्वं मुरारीहृदयेश्वरीं भजे सरिसिजनिलये सरोजहस्ते धवलदमांशु गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यम् दिग्धस्तिभिर्कनकुम्भमुखावदष्टिस्वर्वाहिनी विमलचारुजलप्रदाङ्गी प्रातर्नमामि जगतां जननी नमेशलोकाधिनाथगृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयाय देवी प्रसीद जगदीश्वरि लोकमातः कल्याणगातकमलेक्षणजीवनाथे दारिद्र्यभीतिहृदयं शरणागतं मालोकय प्रतिदिनं सदयैरपाङ्गैः स्तुवन्ति ये स्तुतिभिर्मुभिरन्वयं त्रयीमयीं त्रिपुरं मातरं रमां गुणादिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धिभाविताशया इति श्रीमद्शङ्कराचार्यविरचितं श्रीकनकधारास्तोत्रं सम्पूर्णम्।